नमो नमः। अद्य अहं श्रीमतः स्वामी विवेकानन्दस्य मतस्य उपरि किञ्चित् वदिष्यामि। स्वामिना कथितं यदा यदा अहं अस्माकं वयसेन आधिक्यं प्राप्नोमि, यदा यदा अस्माकं वयसे वृद्धिर्भवति, यदा यदा एकः बालः वृद्धः भवति, वृद्धः भवति नाम अनुदिनं वर्धते, यदा एकः बालः बालात् एव किशोरावस्थां प्राप्नोति, किशोरावस्थायाः अनन्तरं युवावस्थां प्राप्नोति, तदनन्तरं परिवारे संन्यासावस्थाङ्गेव प्राप्नोति, क्रमशः कुमारावस्था, बाल्यावस्था, कुमारावस्था, यौवनावस्था, पुनश्च वार्धक्यावस्था अपि समयाति। एतासु अवस्थासु मनुष्यः चिन्तनशीलः भवति। यदा मनुष्यः चिन्तनं करोति सर्वासु अवस्थासु, तस्य चिन्तनं कुत्रचित् बहु उत्तमरूपेण फलदायकं भवति। यदा कार्ये एव प्रयोगं क्रियते, पुनश्च एते गुणाः, ये गुणाः विकसिताः भवन्ति, ते सर्वे गुणाः एव अस्माकं शरीरे विद्यन्ते। अस्माकं शरीरे धैर्यं वर्तते, भयः अपि वर्तते, अस्माकं शरीरे ज्ञानं वर्तते, अज्ञानम् अपि वर्तते। अर्थात् आत्मनः सत्चिन्तायाः प्रभावेण एव सद्गुणाः विवर्धन्ते। अस्माकं कुचिन्तायाः प्रभावेण एव कुगुणाः प्रवर्धन्ते। अर्थात् सद्गुणानां विजयः कुगुणानाम् उपरि एव भवितव्यः। अतः किं करणीयं? सद्गुणानाम् अन्वेषणं कर्तव्यं, पठनं कर्तव्यं, कथनं कर्तव्यं, वाचनं कर्तव्यम्। अनेन किं भवति? अस्माकं गुणाः एव प्रवर्धन्ते, सद्गुणाः प्रवर्धन्ते। यदा सद्गुणाः प्रवर्धन्ते तदा मनुष्यः स्वस्थः भवति, विचारः तस्य स्वस्था भवति, उत्तमा भवति, तस्य आत्मिकशक्तिः प्रवर्धते, सः अनुदिनं विवर्धते। अतः मनुष्यः उत्तमां चिन्तां कुर्यात् इति। अनया चिन्तया मनुष्यस्य ज्ञानं प्रवर्धते। अतः स्वामिना कथितं पौरुषत्वम् एव पुरुषे स्त्रियाञ्च वर्तते। अतः पौरुषत्वस्य विकासः करणीयः, पौरुषत्वस्य विकासः एव स्वामी विवेकानन्दस्य नवीनं चिन्तनम् अभ्यासेन एव प्रवर्धते। अत्र कार्पण्यं न करणीयं, नूतनं चिन्तनम् एव अवश्यं करणीयं। सद्ग्रन्थानाम् अध्ययनेन, सत्पुरुषैः सह सम्मेलनेन, तदनन्तरं सद्गुणानां प्रयोगः व्यवहारे करणीयः। यदा सद्गुणानां प्रयोगः जीवने क्रियते तदा सद्गुणाः प्रवर्धन्ते। तद्वत् सर्वेभ्यः जनेभ्यः कृते, सर्वेषां जनानां कृते अयं गुणः, अयं सद्गुणः एव प्रभावशाली भवति, अन्ये अपि सद्गुणान् अनुकुर्वन्ति। यथा स्वामिना उक्तं, स्वामी कथयति, स्वामी विवेकानन्दः कथयति, सर्वे श्रोतारः तद्वत् आचरणं कुर्वन्ति। महात्मा गान्धी कथयति, अन्ये श्रोतारः तद्वत् आचरणं कुर्वन्ति।
सरदार वल्लभ भाई पटेल महोदय कथयति अन्ये अपि अनुकुर्वन्ति। अनुकरणस्य प्रक्रिया मनुष्येषु दृश्यन्ते। मनुष्येषु सद्गुणाः सन्ति, सद्गुणानां प्रभावेण एव अस्माकं ये सद्गुणाः सन्ति ते विकसितव्य। सर्वे सद्गुणाः अस्माकं शरीरे एव निवसन्ति, मनसि निवसन्ति, बुद्धौ निवसन्ति। अतः सद्गुणानां विकसनं कर्तव्यं, सद्गुणानां प्रयोगः अपि जीवने करणीयं। प्रयोगेण मनुष्यः समृद्धशाली प्रगतिशीलः भवति, स्त्री अपि प्रगतिशीला भवति, समृद्धा भवति। अतः सद्गुणानां प्रयोगः अस्माकं जीवने अवश्यं कर्तव्यम्। एतत् कर्तव्यम् एव नवीनधर्मस्य प्रयोगः दैनन्दिनजीवने इति यदि मनुष्यः कथयति तत् सत्यं भवति। अर्थात् धर्मस्य प्रयोगः व्यवहारे भवितव्यः, नीतीनां प्रयोगः व्यवहारे भवितव्यः। एतत् जीवनं सुन्दरं करोति, अत्र सन्देहः नास्ति। नमो नमः।